ॐ श्री कात्यायनी श्रीकात्यायनीदेवी प्रारम्भः ॐ कल्याण्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ मायायै नमः ॐ त्रिपुरसुन्दरीयै नमः ॐ सुन्दरीयै नमः सौभाग्यवत्यै नमः ॐ क्लींकार्यै नमः ॐ सर्वमङ्गलायै नमः ॐ ह्रीङ्कार्यै नमः ॐ स्कन्दजनन्यै नमः ॐ परायै नमः ॐ पञ्चदशाक्षै नमः ॐ त्रिलोक्यमोहनाधीशायै नमः ॐ सर्वाशापूरवल्लभायै नमः सर्वसंक्षोभणाधीशायै नमः ॐ सर्वसौभाग्यवल्लभायै नमः ॐ सर्वार्धसाधकाधीशायै नमः ॐ सर्वारक्षकाराधिपायै नमः ॐ सर्वरोगहराधीशायै नमः ॐ सर्वसिद्धिप्रदाधिपायै नमः ॐ सर्वानन्दमयाधीशायै नमः ॐ योगिनीचक्रनायिकायै नमः ॐ भक्तानुरक्तायै नमः ॐ रक्ताङ्गै नमः ॐ शङ्करार्धशरीरण्यै नमः ॐ पुष्पबाणेक्षुकोदण्ड नमः ॐ पाशाङ्कुशकरायै नमः ॐ उज्ज्वलायै नमः ॐ सच्चिदानन्दलह्यै नमः ॐ श्रीविद्यायै नमः ॐ परमेश्वर्यै नमः ॐ अनङ्गकुसुमोद्यानाय नमः ॐ चक्रेश्व्यै नमः ॐ भुवनेश्वर्यै नमः ॐ गुप्तायै नमः ॐ गुप्ततरायै नमः ॐ नित्यायै नमः ॐ नित्यक्लिन्नायै नमः ॐ मदद्रवायै नमः ॐ मोहिन्यै नमः ॐ परमानन्ददायै नमः ॐ कामेश्यै नमः ॐ तरुणीकलायै नमः ॐ कलावत्यै नमः ॐ भगवत्यै नमः ॐ पद्मरागकिरीटिकायै नमः ॐ रक्तवस्त्रयै नमः ॐ रक्तभूषायै नमः ॐ रक्तगन्धानुलेपनायै नमः ॐ सौगन्धिककलशद्वेण्यै नमः ॐ मन्त्रिण्यै नमः ॐ तन्त्ररूपिण्यै नमः ॐ तत्त्वमध्यै नमः ॐ सिद्धान्तपुरवासिन्यै नमः ॐ श्रीमत्यै नमः ॐ चिन्मयायै नमः ॐ देव्यै नमः ॐ कौळिन्यै नमः ॐ परदेवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वशिन्यै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वमातृकायै नमः ॐ विष्णुस्वस्ते नमः ॐ वेदमध्यै नमः ॐ सर्वसत्प्रदायिन्यै नमः ॐ किङ्करीभूतगीर्वाण्यै नमः ॐ सुधा वापि विनोदिन्यै नमः ॐ मणिपुरसमासीनायै नमः ॐ अनाहताब्जनिवासिन्यै नमः ॐ विशुद्धचक्रनिलयायै नमः ॐ आज्ञापद्मिनिवासिन्यै नमः ॐ अष्टत्रिशत्कलामूल्यै नमः ॐ सुषुम्नाद्वारमध्यगायै नमः ॐ योगीश्वरमनोध्येयायै नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्रचूडायै नमः ॐ पुराणागमरूपिण्यै नमः ॐ ॐकार्यै नमः ॐ विमलायै नमः ॐ विद्यायै नमः ॐ पञ्चब्रह्मरूपिण्यै नमः ॐ भूतेश्वर्यै नमः ॐ भूतमध्यै नमः ॐ पञ्चाशत्पीठरूपिण्यै नमः ॐ षोडान्यासमहारूपायै नमः ॐ कामाक्षै नमः ॐ दशमातृकायै नमः ॐ आधारशक्त्यै नमः ॐ अरुणायै नमः ॐ लक्ष्म्यै नमः ॐ त्रिपुरभैरव्यै नमः ॐ रहत्पूजा समलोलायै नमः ॐ त्रिकोणमध्यनिलयायै नमः ॐ बिन्दुमण्डलनिलयायै नमः ॐ वसुकोणपुरावासाय नमः ॐ दशार्द्वयवासिन्यै नमः ॐ चतुर्दशारचक्रस्तायै नमः ॐ वसुपद्मनिवासिन्यै नमः ॐ स्वराब्जपत्रनिवासिन्यै नमः ॐ वृत्तत्रयनिवासिन्यै नमः ॐ चतुरस्रस्वरूपास्यायै नमः ॐ नवचक्रस्वरूपिण्यै नमः ॐ महानित्यायै नमः ॐ विजयायै नमः ॐ कात्यायण्यै नमः इति श्रीकात्यायनी अष्टोत्तरशतनामावळि सम्पूर्णम्